श्री गुरुभ्यो नमः। श्री शिव क्षेत्र वर्णनम्। ओम कुंभेश्वर महास्वामी मंगलांबानुत शिवः अरुणाचलनाथश्च अपीतकुचयायुतः कुन्तलाम्बासमेतश्च मातृभूतेश्वर शिवः जम्बुनाथ महादेव अखिलाण्डेश्वरी प्रियः श्वेतारण्य महामूर्तिः ब्रह्मविद्यामनोहरः अभिरामी मनोहारी अमृतघटनायकः पशुपतिः महादेवः पञ्चाननः सुशोभितः रामनाथ महालिङ्गः रामचन्द्रसुपूजितः पर्वतवर्धिनीशश्च कोटितीर्थप्रभाववान् विशालाक्षी मनोलासः विश्वनाथः महाप्रभुः कालः क्रूरः कपालश्च चण्डोन्मत्तश्च भैरवः उग्रः संहाररूपश्च ज्ञानमुक्तिप्रदायकः कर्पकाम्बात्मभूतश्च कपालीश्वरमूर्तिमान् अन्नपूर्णासमेतश्च वाराणसीपुराश्रयः सोमनाथस्तथोंकारो महाकाळश्च भैरवः मल्लिकार्जुनमूर्तिश्च वैद्यनाथश्च धिष्णीशः नागनाथश्च विश्वेशः शरण्यो भीमशङ्करः त्र्यम्बकश्च सिंहाद्रौ केदारो हिमवत्तटे ऋक्पक्षिस्कन्दपूज्यश्च वैद्यनाथमहेश्वरः शिवकामिनुताङ्घ्रिश्च श्रीकनकसभापतिः पञ्चनदतटाधीशः धर्मसंवर्धनी प्रियः भद्रकाली मनोहारी वीरभद्र भद्रप्रदः हाटकक्षेत्रवासी च त्यागराजसुधारसः सोमसुन्दरमूर्तिश्च मीनाक्षी प्रियनायकः चिदम्बरनटेशश्च व्याघ्रपादमुनिप्रियः अजपानटनासक्तः कमलाम्बाहृदि स्थितः एकाम्रनाथमूर्तिश्च सत्यव्रतसदाशिवः काञ्चीक्षेत्रनिवासी च कामाक्षी प्रियदर्शनः मध्यार्जुनमहालिङ्गः त्रिपुरारिः शिवङ्करः मन्दस्मितमुखाम्भोजः वालाखिल्यादिपूजितः कालभैरवमूर्तिश्च काशीक्षेत्रप्रकाशकः चिद्बिम्बः कमलानाथः कमलाम्बासुपूजितः गौरीमायूरनाथश्च अभयाम्बात्मविग्रहः तारकब्रह्मरूपश्च महावाक्यादिलक्षितः श्रीकायारोहणेशश्च नीलायताक्षी हृत्स्थितः वामज्ञानप्रसूनश्च कालहस्तीश्वरः शिवः गौरीपतिः सदानन्दः
सर्वाभीष्टफलप्रदः सर्वोपनिषदां सारः सर्वतो नोभिरक्षतु। इति श्री शिवक्षेत्रवर्णनं सम्पूर्णं। शिवार्पणमस्तु।